तस्मै श्रीगुरवे नमः। ॐ बृहस्पते अतीयधन्यो अर्हाद्युमद्विभाविक्षतमुच्यनेषु यद्भीतरिच्यवसक्तप्रजातस्मासूत्रविनम्बेहि चित्रं सप्रततमां मे गोपाय ये च सभ्याः सभासदः तानीन्द्रियावतः कुरु सर्वमागिर्वासदाम्। ॐ महात्मेवच्चो विनवे स्वस्तवयं वेन्धाना अनवयमात्मपरतां कामे अस्मिन् मयि देवात्रविनमादिजनतां मय्यासेवत्तवे योगमोगे दैव्यामासारिणे मोमालिकामङ्गलमत्स्यनां विश्वे विजवासो अधिभोजकामे देवेश्वरवे ऋणकृतस्मे बृहस्पते अतीयधन्यो अर्हाद्युमद्विभाविक्षतमुच्यनेषु यद्भीतरिच्यवसक्तप्रजातस्मासूत्रविनम्बेहि चित्रं सप्रततमां मे गोपाय ये च सभ्याः सभासदः तानीन्द्रियावतः कुरु सर्वमागिर्वासदाम्। ॐ महात्मेवच्चो विनवे स्वस्तवयं वेन्धाना अनवयमात्मपरतां कामे अस्मिन् मयि देवात्रविनमादिजनतां मय्यासेवत्तवे योगमोगे दैव्यामासारिणे मोमालिकामङ्गलमत्स्यनां विश्वे विजवासो अधिभोजकामे देवेश्वरवे ऋणकृतस्मे ऋग्यजानो हरितस्सन्मयं स्वतस्मिन्नवे समप्रायेषु मातराणाः वदन्ति सानो मन्द्रेशमोऽध्यन्दुहानाद्येनुर्वागस्मानुपशुद्धैतु अयं मोक्तस्वभोक्तोऽस्तु केतुस्वमे सूर्यादिमानं यतो बृहस्पतिः ब्रुवन्त इन्द्रश्चाग्निश्चरासुरमागयताम् ध्रुवं देवतस्यामो सरसंगतां लोकाभिरामं श्रीरामं प्रियो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। अरुन्धतिवसिष्ठाभ्यां नमः। श्री सीतारामाभ्यां नमः। सर्वेभ्यो महाजनेभ्यो नमः। अयं मुहूर्तः सुमुहूर्तो अस्तु ब्रह्मकर्मसमारम्भे ॐ भूः ॐ भुवः ॐ सुवः ॐ जनः ॐ तपः ॐ आपो ज्योतिरसोमृतं वातदखे द्वारा श्रीपरमेश्वरं प्रीत्यर्थं शुभे स्वपने मुहूर्ते श्रीमहाविष्णुस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतपराकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे अस्मिन् वर्तमानव्यवहारिकचान्द्रमानेन श्रीक्रोधिनाम संवत्सरे दक्षिणायने शरदृतौ आश्वेयुजमासे शुक्लपक्षे प्रतिपत्तिथौ गुरुवासरे सुमनक्षत्रे एवं गणविशेषनिष्ठायां शुभदिनौ श्रीमान् स्याद्या कलशसुमुखे विष्णुकण्ठे रुद्रसमाश्रिताः मूले तत्प्रस्थितौ ब्रह्मण मध्ये मातृगणाः स्मृताः वृक्षोत्सादनाः सर्वे सप्तद्वीपाः धर्मणः अंगैश्च हरिताः सर्वे कलशाम्बुसमाश्रिताः
आकलसे एषदामधुपवित्रे वर्षिष्यते कामेरचलेऽस्मिन् सन्निधिङ्कर आयान्तो श्रीमहागणाधिपतिपूजार्थं दुर्दक्षैकारकाः कलशोदकेन पूजाद्रव्याणि देवम् आत्मानं च सम्प्रोक्ष्य ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनां ज्येष्ठराजं ब्रह्मणस्पत आनशन्नन्नोतिभिस्सेदसादनं श्रीमहागणाधिपते नमः ध्यायामि आवाहयामि नवरत्नखचितसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि ओम आपोहिष्ठामयो भवस्तानभोज्ये महेरणाय चक्षुषे योगस्यवतमोहते विशृण्याम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्त्रीलिङ्गे तुष्टुवांसस्तनोभिः దీపానికి పసుపు రాసిన ముగ్గురికి దాన్ని వేసి దాన్ని పెట్టి ఉట్టి వేసి ఉట్టి వేసామా పాదయోపాద్యం సమర్పయామి హస్తయోపాద్యం సమర్పయామి ముఖ్యార్థం సమర్పయామి స్నపయామి శుద్ధోదకస్థానం సమర్పయామి వస్త్రార్థం అక్షతాన్ని సమర్పయామి యజ్ఞోపితార్థం పుష్పం సమర్పయామి గంధార్థం గంధం సమర్పయామి ఇది శ్రీచంద్రం సమర్పయామి आयनते परायण ओम भवस्य देवसुते नमः सर्वस्य देवसुते नमः ईशानस्य देवसुते नमः सुदय देवसुते नमः रुद्रस्य देवसुते नमः उग्रस्य देवसुते नमः भीमस्य देवसुते नमः महतो देवसुपत्न्ये नमः नानाविध रूपदीपानन्तरं ख्यन्तोत्यां नैवेद्यं एल्लू अट्टुकोंडु बेट्टे ओम भर्गो स्वाहा दीपं वेलिगिंचाक नैवेद्यं ओम भर्गो स्वाहा उत्सवत्रकरण्यं भर्गो दर्शयामि योगं प्रचोदयात् सत्यं कर्तव्यं प्रश्नामि अमृतमस्तु श्री महाकाली महालक्ष्मी सरस्वती स्वरूपा दीपगौरी देवताभ्यो नमः अवसरार्थं कदलीफलं निवेदयामि ओम प्रणयस्व परमस्व यनस्व धनस्व समानस्व मध्यमध्यपानं समर्पयामि उष्णोदकस्थानं समर्पयामि ओम ऐं ह्रीं तैलाभ्यङ्गनस्थानं समर्पयामि ओम ऐं ह्रीं कमलाभ्य कामेश्वरदेवताभ्यो नमः पुष्पमालिकां धारयामि ओम ऐं ह्रीं कमलाभ्य कामेश्वरदेवताभ्यो नमः कामेश्वरदेवताभ्यो नमः पुष्पैः पूजयामि कुंकुम जय ओम भवस्य देवस्वत्यै नमः सर्वस्य देवस्वत्यै नमः ईशानस्य देवस्वत्यै नमः वसुदेव देवस्वत्यै नमः रुद्रस्य देवस्वत्यै नमः उग्रस्य देवस्वत्यै नमः भीमस्य देवस्वत्यै नमः महतो देवस्वपत्न्यै नमः नानाविधपरिमलपत्रपुष्पकुङ्कुमाक्षतैः पूजां समर्पयामि ओम ऐं ह्रीं श्रीं धूपमाग्रापयामि ओम ऐं ह्रीं श्रीं कामेश्वरदेवताभ्यो नमः दीपं दर्शयामि ओम ऐं ह्रीं श्रीं देवताभ्यो नमः नैवेद्यं मधु निवेद्यं समर्पयामि गिन्निచ్చాను అక్కడికి నేను తీసుకున్న నైవేద్యం తావల్ బాగా బోలిచ్చేదాన్ని ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तयन् प्रपञ्चामि अमृतमस्तु श्रीमत्कामेश्वरदेवताभ्यो नमः अवसरार्थं मधु निवेदयामि ओम प्राणाय स्वाहा ओम वाणाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानं समर्पयामि अमृतावतां सूत्रावसं समर्पयामि हस्तवृक्षाणां पादवृक्षाणां पुनरर्घ्यं समर्पयामि ओम ऐं ह्रीं श्रीं कामेश्वरदेवताभ्यो नमः मुखसंस्कारार्थं पुष्पार्घ्यं समर्पयामि आवाहनं समर्पयामि शरण्ये नारायण नमोस्तुते कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो विद्युः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् महाकाली महालक्ष्मी सरस्वती स्वरूपा श्रीमत्कामेश्वरीदेव्यै नमः आसनं समर्पयामि अश्वपूर्वामृतमध्यामस्तिनाथप्रबोधिनी शरीं देवीं उपयेत् ओम सर्वमङ्गलमाङ्गल्ये सर्वार्थसाधिके शरण्ये त्र्यम्बके नमोस्तुते कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो विद्युः प्रचोदयात्
तन्नो मे प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मवत्यै च धीमहि तन्नो वाणी प्रचोदयात् नारायण नमोस्तुते कात्यायनाय विद्महे गन्धर्वाय तन्नो लक्ष्मी प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् यो वेदात् सर्वप्रोक्तो वेदान्ते च पुरुषः तस्य प्रकृतिरेवस्य महाकाली महालक्ष्मी महासरस्वती स्वरूपा श्रीमत्कामेश्वरी नमः वेदोक्तसुवर्णमन्त्रं समर्पयामि यानि यानि जन्मानि जन्मानि च तानि पुरुषसर्वप्रकृते पापो तस्मात् आत्मोपचारान् समर्पयामि गृहाभ्यां नमस्कारं उच्यते साष्टांगनमस्कारान् समर्पयामि छत्रमाच्छादयामि चाम्रेण विद्यामि चन्द्रस्यामि कीर्तनश्रावयामि आन्दोलकादि समस्त देवोपचारान् समर्पयामि समस्त राजोपचारान् समर्पयामि यस्य पूजाजनामो